ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः दक्षोविरिञ्जतनयोतमनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडशचापकन्यां धर्मे त्रयोदश ददौ पितृशुस्वतां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिता कृदतूर्यघोषा पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौखा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिता कृदतूर्यघोषा पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौखा दैत्यं सहस्रकवचं कवचैपरीतं साहस्रवत्सरतपःसमराभिलव्यै पद्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कडममुं न्यहतां सलीलम् अन्वाचरन्नुपदिशन्नभिमोक्षधर्मम् त्वं भ्रातृमान् भदरिकाश्रममद्य वात्सी शक्रोदते शमतपोबलनिःसहात्मा दिव्याङ्गना कान्दाकडाक्षविशिखैर्विकसद्विलासै विद्यन्मुहुर्मुहुरकम्बमुदीक्ष्य च त्वां बीधस्त्वयात जगते मृदुहासभाजा भीत्यालमङ्गज मन्मानसं त्विहजुषध्वमिति ब्रुवाणा त्वं विस्मयेन प्रादर्शयस्वपरिचारककातराक्षी सम्मोहनाय मिलिता मदनातयस्ते त्वद्दासिकापरिमलैकिलमोहमापो दत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनि पुनरुर्वशीताम् दृष्टोर्वशीं तव गदां च निशम्य शक्र पर्याकुलो जनि भवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोदिको वरदकृष्णतनुस्त्वमेवां दक्षस्तु धातुरतिलाळनया रजोन्दो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्दसभवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रूतेशमर्दितमकः सदुकृतशीर्षो देवप्रसादितहराददलब्धजीवा पूरितकृतुवरः पुनरापशान्तिं स त्वं प्रशान्तिकर पाहि मरुत्पुरेश सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दगोविन्द